श्रीमद् वाल्मीकि रामायणं किष्किंधा कांडं नवमः सर्गः स्त्री हेतुक वैरानुक बंदिना मायाविनाम्ना रात्रिंचरेण निशीते योधु माडूपो वाली मया समं निर्गत्य पलायमान निक्षर पदवीम् अनुसृतः प्राप्त गुहाद्वारः मां सशापतं बहिर्निवेश्य गुहां प्राविशत् वत्सरपर्यन्तं निर्गमाभावा दन्त चासुर कोलाहलतो गुहा निर्गत रुधिर श्रुतेश्च वालिनो नाशं मन्वानोहं शिलया गुहाद्वारं पिदाय निर्गतो अग्रजायोदकं दत्वा किष्किन्धां प्रविष्टः मन् मुद्रया निश्चित वालिनाशैर् मन्त्रिभिः राज्ये अभिषिक्तः प्रत्यागत्य निर्भित्सित मन्त्रिणो वालिनः प्रसादनाय तमभ्यवादयमिति सुग्रीवः कथयति वालीना मम भ्रात्रा ज्येष्ठश्च शत्रुनिषूदनः पितुर्बहुमतो नित्यं मम चापि यथा तथा पुरा पितर्युपरते तस्मिन् ज्येष्ठोऽयमिति मन्त्रिभिः कपीनाभीश्वरो राज्ये कृतः परम सम्मतः राज्यं प्रशासतस्तस्य पितृपैतामहं महत् राज्यं प्रशासतस्तस्य पितृपैतामहं महत् अहं सर्वेषु कालेषु प्रणतः प्रेष्यवस्थितः मायावी नाम तेजस्वी पूर्वजो दुन्दुभिः सुतः तेन तस्य महत्वैरं वालिनः स्वीकृतं पुरा सतु सुप्ते जने रात्रौ किष्किन्धात् द्वारमागतः नर्दति स्म सुसंरब्धो वालिनं चाहयद्रणे प्रसृप्तस्तु मम भ्राता निर्नर्ददो वैरवस्वनं श्रुत्वा न स्ममृषे वाली निष्पपात जवात्तदा स तु वै निःसृतः क्रोधातं हन्तुमसुरोत्तमं वार्यमाणास्तत स्त्रीभिर्मया च प्रणयात् सतु निर्दूयता सर्वा निर्जगाम महाबलः ततोऽहमपि सौहार्ता निःसृतो वालिना सह सतु मे भ्रातरं दृष्ट्वा मां च दूरादवस्थितम् असुरो जातसन्त्रासः प्रदुद्रावस्तदा भृशं तस्मिन् द्रवति सन्त्रस्ते ह्यावां द्रुततरं गतौ प्रकाशोऽपि कृतो मार्गश्चन्द्रो नो गच्छता तदा शत्रुनैरावृतं दुर्गं धरण्या विवरं महत् प्रविवेशासुरो वेगात् आमासाद्य विष्टितौ तं प्रविष्टं रिपुं दृष्ट्वा बिलं रोषवशं गतः मामुवाच ततो वाली वचनं क्षुभितेन्द्रियः इह तिष्ठाद्य सुग्रीव बिलद्वारि समाहितः यावदत्र प्रविश्याहं निहन्मि समरे रिपुं मया त्वेदद्वच श्रुत्वा याचितः स परन्तपः शाययित्वा च मां पद्भ्यां प्रविवेश बिलं ततः तस्य प्रविष्टस्य बिलं स्राग्रह संवत्सरोगतस्थितस्य स्थितस्य च बिलद्वारि सकालो व्यत्यवर्तत अहं तु नष्टं तं ज्ञात्वा स्नेहादागतसम्भ्रमः भ्रातरं न प्रपश्यामि पापशङ्कि च मे मनः अत दीर्घस्य कालस्य बिलास्तस्मात् विनिःसृतं सफेनं रुधिरं दृष्ट्वा ततोऽहं भृशदुःखितः नर्दतामसुराणां च ध्वनिर्मे श्रोत्रमागतः न रथस्य च सङ्ग्रामे क्रोशतोऽपि स्वनो गुरोः
अहम त्वमगतो बुद्ध्या निर्हैस्तैर्भ्रातरं हतं पिधाय च बिलद्वारं शिलया गिरिमात्रया शोकार्तच्छोदकं कृत्वा किष्किन्धामागतः सखे गूहमानस्य मे सत्त्वं यत्नतो मन्त्रिभिः श्रुतं ततोऽहं तैः समागम्य समेतैरभिषिक् शेचितः राज्यं प्राशसतस्तस्य न्यायतो मम राघव आजगामरिपुं हत्वा दानवं स तु वानरः अभिषिक्तं तु मां दृष्ट्वा क्रोधात् संरक्तलोचनः यदीयान् मन्त्रिणो बद्ध्वा परुषं वाक्यमब्रवीत् निग्रहे च समर्थस्य तं पापं प्रति राघवम् न प्रावर्तत मे बुद्धिर्भ्रातृगौरव यन्त्रितो हत्वा शत्रुं स मे भ्राता प्रविवेश पुरं तदा मानयस्तं महात्मानं यतावञ्च पिवादयम् उक्ताशनाशिषस्तेन प्रहृष्टेनान्तरात्मना नत्वा पादामवहं तस्य मुकुटेन स्पृशं प्रभो अपि वाली मम क्रोधान्न प्रसादं चकारसः इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये किष्किन्धाकाण्डे नवमः सर्गः।